भक्तजनों, आपका हमारे चैनल देविक मंत्र पर हार्दिक स्वागत है। भक्तजनों, भगवान शिव के क्रोधित होने पर भगवान काल भैरव की उत्पत्ति हुई थी। काल भैरव भगवान शिव का ही रूप है। मान्यता है कि सच्चे मन व पूर्ण निष्ठा के साथ भगवान काल भैरव की पूजा आराधना की जाए तो वे तुरंत ही फल प्रदान करते हैं। इसलिए अगर कोई भक्त रविवार के दिन इनके किसी एक मंत्र का 108 बार का जाप या श्रवण करता है तो उसके जीवन में सब कुछ अच्छा घटित होने लगता है। उसकी सभी मनोकामनाएं पूर्ण होने लगती है और सारे कष्ट दूर हो जाते हैं। भक्तजनों, क्या आप शत्रुओं से मुक्ति पाने का उपाय ढूंढ रहे हैं या आप शत्रुओं से बहुत परेशान हो चुके हैं? शत्रु हाथ धोकर आपके पीछे पड़ गया है तो आपको निराश होने की कोई जरूरत नहीं है, क्योंकि आज का मंत्र आपको आपके शत्रुओं से छुटकारा दिला सकता है। बस आपको इस मंत्र को नियमित सुबह और शाम 108 बार उच्चारण करना है या सुनना है। आप देखेंगे कि कुछ ही दिन के जाप या श्रवण मात्र से आपके शत्रु का मन आपके प्रति बदलने लगेगा और आपका शत्रु आपसे माफी मांगने के लिए बेचैन होने लगेगा। तो आइए भक्तजनों, ज्यादा समय ना गवाते हुए भगवान काल भैरव के इस गुप्त मंत्र का 108 बार उच्चारण कर लेते हैं। परंतु उससे पहले अगर आपने हमारे चैनल दैविक मंत्र को सब्सक्राइब नहीं किया है तो सब्सक्राइब अवश्य कर ले, साथ ही बेल आइकन को ऑल पर जरूर क्लिक कर लीजिएगा और कमेंट बॉक्स में जय काल भैरव अवश्य लिख दीजिएगा। तो भक्तजनों, मंत्र इस प्रकार है। ॐ एकदन्त महाकाय कल्पान्तदोहनं भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। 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 ॐ एकदन्त महाकाय कल्पान्तदोहनं। भैरवाय नमस्तुभ्यं। अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्त महाकाय कल्पान्तदोहनं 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 भैरवाय नमस्तुभ्यं। अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्त महाकाय। कलिपान्तदोहनं भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्तमहाकाय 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 कलिपान्तदोहनं भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्तमहाकाय। कलिपान्तदोहनं। भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्तमहाकाय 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 कलिपान्तदोहनं। भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्तमहाकाय। कल्पान्तदोहनं भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ तीकृदन्तमहाकाय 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 कल्पान्तदोहनं भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ एकदन्त महाकाय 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 कल्पान्तदोहनं भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्त महाकाय कलिपान्तदोहनं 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 भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी। ॐ तीकिदन्त महाकाय कल्पान्तदोहनं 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 भैरवाय नमस्तुभ्यं अनुज्ञानदातुर्माहिषी।